जानकीकान्तस्मरणं जय जय राम राम। एकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं। श्रीहरये नमः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं। ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपदवरारोहा प्रवाते कदलीयथा आच्छाद्योदरमूरुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तां नावं सन्नमिवार्णवे असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः मलमण्डनदिग्धाङ्गीं मण्डनार्गाममण्डितां मृणाली पङ्कदिग्धेवा विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैः यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां वेष्टमानां यथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशीलकुले जाताम् आचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कले अभूतेनापवादेन कीर्तिं न पतितामिव आम्नाया नामयोगेन विद्यां प्रचितिलामिव सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणाम् आशां प्रतिहतामिव आयतीमिव विध्वस्ताम् आज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहृतामिव पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव प्रभामिव तमोध्वस्ताम् उपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुग्रस्तेन्दुमण्डलाम् उत्कृष्टवर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव उत्कृष्टवर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टाम् आकुलां पद्मिनीमिव पतिशोकातुरां शुष्कां नदीं विस्रवितामिव परया मृजया हीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोजितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां गृहीतमालिकां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनां अल्पाहारां तपोधनां
आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवं समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। श्रीहरये नमः। समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे 19 सर्गः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम जय आञ्जनेयस्वामी।